इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी अथ च बांग्लादेशस्य प्रधानमन्त्री शेख हसीना अद्य नवदिल्ल्यां भारत बांग्लादेशयोः मध्ये परस्पर सहयोगं सम्बन्धाञ्च सुदृढं कर्तुं द्विपक्षीय वार्तोपवेशनं कृतवन्तौ। रक्षामन्त्री श्री राजनाथ सिंहः अद्य उलानबातर नगरे मंगोलिया देशस्य स्वसमकक्षेन सैकान बायर गुरसेट इत्यनेन सह गोष्ठीं कृतवान्। विदेशमन्त्री डॉ जयशंकरः उक्तवान् यत् भारत ऑस्ट्रेलियो सम्बन्ध अधुना उच्चकक्षायां गतः। केन्द्रसर्वकारः राष्ट्रिय सहकार नीतेः प्रारूपं निर्मातुं पूर्वकेन्द्रीय मन्त्रिणः सुरेश प्रभोः आध्यक्ष्ये राष्ट्रिय स्तरस्य समितेः गठनस्य घोषणाम् अकरोत्। दिल्ली आबकारी नीति प्रकरणमाधृत्य अद्य प्रवर्तन निदेशालयः अन्वेषणाभियानम् अकरोत्। अपि च कर्णाटकस्य मुख्यमन्त्री सी बसवराज बोम्माई अद्य अवदत् यत् विगतेष् नवतिवर्षेष् बेंगलुरुनगरे सम्भूतास् प्राकृतिक आपदास् एषा स्थितिः भयावहः वर्तते। प्रियाः श्रोतारः, देशे कोविड महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानताम् नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, दैहिक दूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्रमोदी अथ च बांग्लादेशस्य प्रधानमन्त्री शेख हसीना अद्य नवदिल्ल्यां भारत बांग्लादेशयोः मध्ये परस्पर सहयोगं सम्बन्धाञ्च सुदृढं कर्तुं द्विपक्षीय वार्तोपवेशनं कृतवन्तौ। द्वयोः नेतृत्वे भारत बांग्लादेशयोः प्रतिनिधिमण्डलस्तरीया वार्ता संजाता। प्रधानमन्त्री नरेन्द्रमोदी शेख हसीना च वार्तायाः अनन्तरं संयुक्तरूपेण मैत्री सुपर थर्मल पावर प्रोजेक्ट इत्यस्याः परियोजनायाः प्रथमचरणस्य अनावरणं कृतवन्तौ। अवधेयं यत् अस्याः परियोजनायाः निर्माणं भारतस्य वित्तपोषण योजनायाः अन्तर्गतं क्रियते। अनया बांग्लादेशस्य राष्ट्रियोर्जाक्षमतायां 20+3% मेगावाट परिमिता विद्युदूर्जा योजयिष्यते। द्वयोः देशयोर्मध्ये जलसंसाधन रेलयात्रा विज्ञान प्रौद्योगिकी अन्तरिक्ष प्रौद्योगिकी प्रभृतिषु विषयेषु सप्तसन्धयः संजाताः। एतास् प्रसारभारती बांग्लादेश टेलीविजन इत्यनयो मध्ये प्रसारणक्षेत्रे सहयोगं वर्धितुं सन्धिज्ञापनम् अपि सम्मिलितमस्ति। प्रधानमन्त्री मोदी कुशियारा नद्याः जलवितरणे एकां महत्वपूर्ण सन्धिम् अपि उद्घोषितवान्। अनया भारतस्य दक्षिण असम प्रदेशाय बांग्लादेशस्य सिलहटक्षेत्राय च लाभः भविष्यति। प्रधानमन्त्री श्रीमोदी विश्वासं प्रकटितवान् यत् भारत बांग्लादेशयोः सम्बन्धाः नवोन्नतिं सम्प्राप्स्यन्ति। सः प्रोक्तवान् यत् बांग्लादेशस्य प्रधानमन्त्रिणा सह जातायां वार्तायां द्विपक्षीय क्षेत्रीय अन्ताराष्ट्रिय विषयेष् विचार विमर्शं सञ्जातम्। सः इदमपि प्रोक्तवान् यत् द्वयोः देशयोः मध्ये व्यापारः तीव्रगत्या प्रवर्धते। प्रधानमन्त्रिणा उल्लेखः कृतः यत् बांग्लादेशः विकासक्षेत्रे व्यापारे च भारतस्य महत्वपूर्णः सहयोगी वर्तते। वार्तोपवेशने द्वयोः देशयोः मध्ये सम्पर्कोर्जा जलसंसाधन व्यापार निवेश सीमा प्रबन्धन सुरक्षा विकास सहयोग चेत्यादिभिः सह बहुपक्षीय विषयेष् विमर्शः सञ्जातः। ध्यानास्पदं वर्तते यत् श्रीमती हसीना भारतस्य चतुर्दिवसीय यात्रायां ह्यः दिल्लीं प्राप्तवती। अद्य प्रातः राष्ट्रपतिभवने तस्याः परम्परागतरूपेण स्वागतं कृतम्। इतः पूर्वं पत्रकारैः सह जातायां वार्तायां बांग्लादेशस्य प्रधानमन्त्री प्रोक्तवती यत् भारतं बांग्लादेशस्य मित्रमस्ति। तया बांग्लादेशस्य मुक्तिसंग्रामे भारतस्य योगदानम् अपि स्मृतम्। रक्षामन्त्री राजनाथ सिंहः अद्य उलानबातर नगरे मंगोलिया देशस्य स्वसमकक्षेन सैकान बायर गुरसेट इत्यनेन सह गोष्ठीं कृतवान्। समागमेऽस्मिन् भारत मंगोलिया रक्षा सहकारेष् द्रतगतिं साधयित्ं तयोः मध्ये गहन विमर्शः अभवत्। ट्वीट सन्देश माध्यमेन श्री सिंहः उक्तवान् यत् भारतं मंगोलिया देशेन सह
बहुपक्षीय सहयोगम् अधिकं सुदृढं कर्तुं प्रतिबद्धमस्ति। अस्यां यात्रायां रक्षामन्त्री श्री राजनाथ सिंहः मंगोलिया देशस्य राष्ट्रपतिना यू खुरेल सुख इत्यनेन सह अपि मिलितवान्। अथ च मंगोलिया संसदः अध्यक्षेण जन्दल शतरेण सह अपि मिलित्वा संवादं कृतवान्। विदेशमन्त्री डॉ जयशंकरः उक्तवान् यत् भारत ऑस्ट्रेलियोः सम्बन्ध अधुना उच्चकक्षायां गतः। ऑस्ट्रेलिया भारततयोः मध्ये संवादं दृश्यसंवाद माध्यमेन सम्बोधयन् श्री जयशंकरः अवदत् यत् सशक्तनेतृत्वेन अधिकमुक्तविनिमयेन च निकट सहकार्यस्य समन्वयस्य च परस्परलाभाः बहिरागताः। अधिक राजनैतिक विश्वासः सशक्त रक्षा सहकार्यं च मालाबार विंशति युद्धाभ्यासः इत्यस्मिन् ऑस्ट्रेलिया देशस्य सहभागितायाः कृते बलम् अयच्छत्। संस्कृतवार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ newsonair इति चलदूरभाष्यतन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रसर्वकारः राष्ट्रियसहकारनीतेः प्रारूपं निर्मातुं पूर्वकेन्द्रियमन्त्रिणः सुरेशप्रभो आध्यक्ष्ये राष्ट्रियस्तरस्य समितेः गठनस्य घोषणाम् अकरोत्। पूर्वकेन्द्रियमन्त्रिणः सुरेशप्रभोः आध्यक्ष्ये अस्यां समितौ आराष्ट्रं 47 सदस्याः सम्मिलिताः भविष्यन्ति। एतेषु सदस्येषु सहकारक्षेत्रस्य प्रतिनिधयः, सहकारिसचिवाः अथ च राज्यानां केन्द्रशासितप्रदेशानां सहकारिसंस्थानां कुलसचिवाः सम्मिलिताः भविष्यन्ति। दिल्ली आबकारी नीति प्रकरणमाधृत्य अद्य प्रवर्तन निदेशालयः अन्वेषणाभियानम् अकरोत्। सूत्रेण उक्तं यत् दिल्ली एनसीआर नगरे, लखनऊ, चंडीगढ़, मुंबई, हैदराबाद नगरेषु तथान्येषु च नगरेषु प्रवर्तन निदेशालय द्वारा सहसान्वेषणं कृतम्। एतत् प्रकरणं केन्द्रीय अन्वेषण विभागस्य प्राथमिकी आधारितम् अस्ति। अस्मिन् प्रकरणे 15 अभियुक्तेषु दिल्ल्याः उपमुख्यमन्त्री मनीष सिसोदिया अपि अस्ति। नवीन मद्यनीतौ नियमानाम् उल्लंघनस्य प्रक्रियागत घोषणां च कारणेन प्राथमिकी कृता आसीत्। कर्णाटकस्य मुख्यमन्त्री श्री बसवराज बोम्माई अद्य अवदत् यत् विगतेष् 90 वर्षेष् बेंगलुरुनगरे सम्भूतासु प्राकृतिक आपदासु एषा स्थिति भयावह वर्तते। अद्य बेंगलुरुनगरे वार्ताहरै सह सम्भाषणं कुर्वन् सः उक्तवान् यत् नगरनियमः अथ च अन्ये नागरिक संस्थाः नगरं जनान् च प्राकृतिक आपदः बहिरानेतुम् अहर्निशं प्रयतमानाः सन्ति। आवासीय प्रदेशेभ्यः अथ मार्गेभ्यः जलं निष्कासयितुं बहूनि जलनिष्कासनयन्त्राणि कार्यरतानि सन्ति। नगरं परितः विद्यमानानाम् अतिप्रवाहित सरोवराणां कारणात् नगरस्य एकः भागः जलप्लावितः वर्तते। भविष्ये एतादृश आपदानां निवारणाय आवश्यककार्याणि क्रियन्ते इति च मुख्यमन्त्री अवोचत्। वाणिज्योद्योगमन्त्री पीयूषगोयलः प्रोक्तवान् यत् भारतं विश्वस्य निवेशस्थलेष् एकं प्रमुखम् आकर्षणकेन्द्रं सञ्जातम्। सः प्रोक्तवान् यत् विश्वस्य प्रमुखाः देशाः भारतेन सह स्वसम्बन्धेष् विस्तारमानेतुं प्रयासान् कुर्वन्तः सन्ति। तैः भारतेन सह व्यापार निवेशयोः वृद्धिमानेतुं द्विपक्षीय सहयोगाय उत्सुकता प्रदर्शिता। श्रीगोयलः अमेरिकायां इंस्टीट्यूट ऑफ चार्टर्ड अकाउंटेंट्स ऑफ इंडिया इत्यस्य 6 प्रतिनिधि कार्यालयानां शुभारम्भं कुर्वन् उक्तवान् यत् भारते प्रभावोत्पादकानि परिवर्तनानि आनेतुम् अनेकानि आर्थिक परिष्काराणि कृतानि। अपि च एतैः आर्थिक परिष्कारैः अग्रिमेष् 30 वर्षेष् भारतीयार्थव्यवस्था 30 खर्बुद डॉलर मितायाः भविष्यति। देशे राष्ट्रव्यापि सूच्यौषध प्रदानाभियानान्तर्गतं 270,00,000+ 2 कोटिमिताः जनाः सूच्यौषधं प्राप्तवन्तः। स्वास्थ्यमन्त्रालयः प्रोक्तवान् यत् 20,00,000+ प्रायः सूच्यौषधानि विगत 24 होरास् प्रदत्तानि। प्रायशः 17,00,400+ नूतनानि प्रकरणानि अपि पुष्टिंगतानि। सम्प्रति स्वस्थतामितिः 98.69% प्रतिशतात्मिका अस्ति। इति वार्ताः।